अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य मन की बात इत्येतेन कार्यक्रमेण देश-विदेशानां जनैः सह स्वविचारान् प्रस्तुयात्। कार्यक्रमस्य प्रसारणम् आकाशवाणी दूरदर्शनयोः समस्तवाहिनीभिः क्रियेत। प्रशासनेन संसदः शीतकालिकसत्रात् पूर्वमद्य सर्वदलीयोपवेशनम् आकारितम्। सत्रावधौ लोकसभायाः राज्यसभायाः च सुचारुतया सञ्चालनं सुनिश्चेतुं जायेत विशेषचर्चा। महाराष्ट्र झारखंड राज्ययोः प्रशासन संघटन प्रयासाः समारब्धाः। महाराष्ट्रे महायुतेः अथ झारखंडे इंडी संयुतेः जातः प्रबलः जयः। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य प्रभृति इटली देशस्य त्रिदिवसीय यात्रार्थं गच्छेत्। G7 इत्येतस्य समूहस्य विदेशमन्त्रिणां समायोज्यमाने सम्मेलने कुर्यात् तत्र सहभागितां विदेशमन्त्री। अथ पर्थ क्रिकेट निकषस्पर्धायाः अद्य तृतीयं दिनं भारतीयं दलम् 18,200 धावनाङ्कानां स्वकम् अग्रत्वम् इतोपि अग्रे नेतुं प्रयतेत। अद्य यशस्वी जायसवालः KL राहुल इत्यसौ च कुरुतः सम्यक् प्रदर्शनम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य मन की बात इत्येतेन स्वकेन कार्यक्रमेण देश-विदेशानां जनैः सह स्वविचारान् प्रस्तुयात्। कार्यक्रमस्य प्रसारणम् आकाशवाणी दूरदर्शनयोः समस्तवाहिनीभिः करिष्यते। एष कार्यक्रमः आकाशवाणी समाचारस्य अन्तर्जालफलके न्यूज़ ऑन AIR इत्यस्य अनुप्रयोगे अपि तत्र प्राप्स्यते। दूरदर्शन समाचारस्य प्रधानमन्त्री कार्यालयस्य सूचना प्रसारण मन्त्रालयस्य च यूट्यूब वाहिनीषु साक्षादेश कार्यक्रमः प्रसारितः स्यात्। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्याम् ओडिशा पर्व इत्यस्मिन् कार्यक्रमे भागं गृह्णीयात्। जनान् च असौ तत्र सम्बोधयेत्। ओडिशा रिक्थस्य संरक्षणाय संवर्धनाय च ओडिशा पर्व इत्येतत् नवंबर मासस्य 22 दिनाङ्कतः 24 दिनाङ्कं यावत् आयोज्यते। एतस्मिन् वर्षे ओडिशा राज्यस्य समृद्धरिक्थस्य विविधवर्णयुतानां सांस्कृतिकरूपाणां प्रदर्शनपुरस्सरं राज्यस्य सामाजिकं सांस्कृतिकं राजनीतिकं च लोकाचारं प्रदर्शितं जायते। अद्य ओडिशा पर्व इत्यस्य समापनं जायते इति अवधातव्यम्। भूटानदेशस्य प्रधानमन्त्री शेरिंग तोब्गे इत्यसौ भारतस्य त्रिदिवसीय यात्रायाम् अद्य नवदिल्लीं प्राप्नुयात्। शेरिंग तोब्गे इत्येषः श्वः दिल्ल्याम् एकस्मिन् कार्यक्रमे भागं गृह्णीयात्। मंगलवासरे मध्याह्ने च असौ स्वदेशं प्रत्यागच्छेत्। इतः पूर्वं जनवरी मासे प्रधानमन्त्रिणः कार्यभारसम्भालनानन्तरं भूटानस्य प्रधानमन्त्री मार्च मासे स्वीय प्रथम विदेशयात्रायाम् अपि भारतम् आगतवान् आसीत् इति विशेषः। महाराष्ट्र विधानसभा निर्वाचने अथ अन्येषु उपनिर्वाचनेषु भाजपा इत्येतस्य दलस्य प्रचण्डजयावाप्तेः परं नवदिल्लीस्थिते दलीये मुख्यालये हर्षोत्सवः आचरितं गतः। अत्र प्रधानमन्त्रिणः नरेन्द्र मोदिना भव्यं स्वागतं जातं। प्रधानमन्त्रिणा हस्तोत्थापनपुरस्सरं दलीयकार्यकर्तृवृन्दस्य अभिवादनं स्वीकृतं। तेन ततः विजयाय जनतां प्रति कृतज्ञता प्रकटिता। प्रधानमन्त्रिणा महाराष्ट्रगतः जयः विकासवाद परिवारवादयोः पराजयत्वेन निरूपितः। केन्द्रीय मंत्री अथ भाजपा इत्येतस्य दलस्य च वरिष्ठ नेता नितिन गडकरी इत्यसौ महाराष्ट्रे महायुतेः प्रबलजयमालक्ष्य प्रसन्नतां प्रकटितवान्। अथ जनतया पुनरपि वयम् अधिकोत्तरदायित्ववन्तः कृताः इति प्रतिपादितम्। झारखंड विधानसभा निर्वाचने झारखंड मुक्तिमोर्चा इत्येतेन दलेन स्वीय विजय पताका उत्तोलिता। एनडी संयुत्या निर्वाचनेषु प्रायः
67% विजयः वाप्तः। विधानसभा निर्वाचनेषु झारखंड मुक्तिमोर्चा इत्येतस्य दलस्य नेतृत्वे संयुतेः महाविजयः जातः। संयुतेः तस्मै महाविजयाय हेमंत सोरेन इत्यसौ मतदातृभ्यः आभारं प्रकटितवान्। उत्तरप्रदेशगत विधानसभोपनिर्वाचनक्रमे अपि भाजपा इत्येतस्य दलस्य बहु सम्यक् प्रदर्शनं जातम्। नवसंख्याकेषु आसनेषु एतेन दलेन साक्षात् 6 आसनानि अथ सहयोगिदलसाहाय्येन च एकस्मिन् आसने जयः अर्जितः। प्रशासनेन संसदः शीतकालिकसत्रात् पूर्वम् अद्य सर्वदलीयोपवेशनम् आकारितमस्ति। एतस्य उपवेशनस्य अध्यक्षतां रक्षामन्त्री राजनाथसिंहः करिष्यति। उपवेशने प्रशासनं सत्रावधौ लोकसभायाः राज्यसभायाः च सुचारुतया सञ्चालनं सुनिश्चेतुं सर्वेभ्यः राजनैतिकदलेभ्यः सहयोगाय आह्वानं करिष्यति। सोमवासरादारभ्य डिसेम्बर मासस्य 20 दिनाङ्कं यावत् शीतकालिकसत्रं चलिष्यति। संविधानदिवसावसरे तावत् नवम्बर मासस्य 26 दिनाङ्के नाम लोकसभा राज्यसभयोः सत्रं न आयोजितं स्यात् इति अवधातव्यम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः साहित्य आज तक इत्येतस्य साहित्योत्सवस्य 7म संस्करणं सम्बोधितवती। एतस्मिन् अवसरे राष्ट्रपतिना प्रसिद्धसाहित्यकारः गुलजार इत्येषः आजीवनोपलब्धिपुरस्कारेण सभाजितः। कार्यक्रमे राष्ट्रपतिवर्या वरिष्ठलेखकेभ्यः उदीयमानप्रतिभावद्भ्यः च तेषां कृतिभ्यः विभिन्नश्रेणीषु साहित्यजागृतिसम्माननम् अपि प्रदत्तवती। अवधेयं यत् राजधान्यां नवदिल्ल्यां मेजर ध्यानचंद राष्ट्रीय क्रीडाङ्गणे एतस्य 3 कार्यक्रमस्य नवम्बर मासस्य 24 दिनाङ्के अर्थात् अद्य समापनं भवेत्। आज से लगभग 45 साल पहले बनी मीरा फिल्म के रूप में गुलजार साहब ने हमारे सिनेमा, समाज और साहित्य को एक कलापूर्ण धरोहर सौंपे। ऐसी कृतियों के लिए मैं आपकी सराहना करती हूँ। मैं मानती हूँ कि महिलाओं के दृष्टिकोण को समझने वाले संवेदनशील पुरुष हमारे समाज को बेहतर बनाते हैं। मुझे ये जानकर बहुत प्रसन्नता हुई है कि आज श्रेष्ठ रचना सम्मान प्राप्त करने वाली उषा प्रियंवदा जी कई दशकों से निरंतर साहित्य सेवा करती रही है। वे महिला अनुभूतियों को आधुनिक सोच के साथ व्यक्त करती रही है। मैं उन्हें हार्दिक बधाई देती हूँ। दिल्ल्याः संगीत नाटक अकादम्यां कलाक्षेत्रे उत्कृष्टप्रदर्शनाय कलाकाराः प्रतिष्ठितेन उस्ताद बिस्मिल्ला खां युवपुरस्कारेण सभाजिताः। नाट्यनिर्देशनक्षेत्रे श्लाघनीयकार्येभ्यः हरिशंकर रवये 22-2000 बिस्मिल्ला खां युवपुरस्कारः प्रदत्तं गतः। बिहारस्य मुजफ्फरपुरवास्तव्यः हरिशंकर रविः कतिपयवर्षेभ्यः नाट्यनिर्देशनमाध्यमेन रङ्गकर्मणः विकासकार्ये सक्रियः अस्ति। भारत ऑस्ट्रेलिया देशयोः मध्ये जायमानायाः क्रिकेट क्रीडायाः पञ्चनिकषस्पर्धा समन्वितायाः शृङ्खलायाः प्रथमनिकषस्पर्धायां ह्यः द्वितीयदिवसस्य अवसानकाले भारतेन स्वीये द्वितीये पर्याये विनाक्षतिं 270 धावनाङ्काः समर्जिताः। यशस्वी जायसवालः 90 धावनाङ्कान् समर्ज्य अथ KL राहुल इत्यसौ 62 धावनाङ्कान् च समर्ज्य क्रीडन्तौ आस्ताम्। प्रथमनिकषस्पर्धायाः अद्य तृतीये दिवसे भारतीयं दलम् 18,200 धावनाङ्कानां स्वकम् अग्रत्वम् इतोपि अग्रे नेतुं प्रयतेत। ध्यातव्यमस्ति यत् ह्यः एव भारतस्य प्रथमे पर्याये निर्मितानां 50,100 धावनाङ्कानां प्रत्युत्तरे ऑस्ट्रेलिया दलं स्वीये प्रथमे पर्याये 4,200 धावनाङ्कानेव अर्जितुं समर्थमभवत्। भारतीयदलनायकत्वं भजमानेन तीव्रकन्दुकक्षेपकेण जसप्रीत बुमराह इत्येतेन ऑस्ट्रेलियादलीयाः 5 क्रीडकाः बहिष्कृताः इति अवधातव्यम्। अनतिचिरमेव दिवं प्रयाताय प्रख्याताय अर्थशास्त्रधुरन्धराय प्रधानमन्त्र्यार्थिकपरामर्शपरिषदः
अध्यक्षाय प्रतिष्ठितानुवादकाय च डॉक्टर विवेकदेवरायवर्याय अनेकगणमान्यैः जनैः भावसम्भृतः श्रद्धाञ्जलिः प्रदत्तं गतः। अत्रावसरे प्रधानमन्त्रिणः नरेन्द्रमोदिनः प्रधानसचिवः प्रमोदकुमारमिश्रः, प्रधानमन्त्रिणः परामर्शकः अमित खरेः, प्रसिद्धार्थशास्त्री मोन्टेक्सिंग आहलूवालिया इत्येषः प्रधानमन्त्र्यार्थकपरामर्शपरिषदः सदस्यो शामिका रवि, संजीव सान्यालो इत्येतौ च उपस्थिताः आसन्। सर्वे अपि दिवङ्गतस्य विवेकदेवरायवर्यस्य अर्थशास्त्रदक्षतां, संस्कृतसम्बद्धाम् अनुवादक्षेत्रगतां च कुशलतां स्मृतवन्तः। I think not only he's worked on economics or translating various scriptures, but day-to-day administrative activity also, his contribution was immense. One thing I was struck that very often we find that academics and researchers find it difficult to explain certain things in a language laymen can understand. And he was possibly one of the exceptions who can explain very complex issues, the exceptional ability to explain concept very in simple language, and that was his strength. दिवंगतस्य डॉक्टर विवेकदेवरायवर्यस्य अर्थशास्त्रादिविषयकयोगदानमाहात्म्यं समेत्य संस्कृतक्षेत्राय विहितानां कार्यविशेषाणां गाम्भीर्यं प्रति संस्कृतजगत्पक्षतः अपि कार्तज्ञं पुरस्कृतम्। दिवंगतः डॉक्टर विवेकदेवरायवर्यः वस्तुतः तस्य यत् कर्तृत्वमस्ति तस्य विषये अत्र नाम सेंट्रल संस्कृत यूनिवर्सिटी केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः एव अत्र विशेषतः विज्ञापयेत्। महोदय, तर्हि अहं ज्ञातुकामः यत् कथमिव असौ प्रेरकः वस्तुतः न केवलम् अर्थशास्त्रीरूपेण, विशेषतः संस्कृतविज्ञरूपेण। दिवंगतः विवेकदेवरायः मत्परिचितः संस्कृतलोकस्यापि अत्यन्तं विश्रुतः विद्वान् आसीत्। स तु अधुना दिवंगतोऽपि चिरञ्जीवी इति अहं मन्ये। सः संस्कृतदूतः भूत्वा अन्येषु क्षेत्रेषु संस्कृतस्य परिचयं कारितवान्। स तु संस्कृतविषये, संस्कृतशास्त्राणां विषये, काव्यानां विषये, ग्रन्थानां विषये न केवलं श्रद्धावान् अपि तु तत्र प्रयासवान् अपि आसीत्। तान् ग्रन्थान् अधीत्य तत्रत्यान् विषयान् सः प्रतिपादयति स्म। अनुवादमपि कृत्वा तेषां ग्रन्थानां प्रचारमपि अकरोत्। अतः तस्य विषये महती श्रद्धा अस्माकं वर्तते। विवेकोऽयं दिवं यातः देवराजस्य सन्निधिम् अमात्यत्वं नरेन्द्रस्य सुरेन्द्राय समर्पितम्। प्रिय वीक्षकाः, वार्तावल्याः च समीक्षकाः, अत्र भवतः सर्वान् संस्कृतानुरागिजनान् वयं सविनयं स्मारयामः यत् दिवङ्गतं प्रख्यातम् अर्थशास्त्रदक्षं संस्कृतानुवादक्षेत्रकुशलं च डॉक्टर विवेकदेवरायवर्यं प्रति श्रद्धाञ्जलिरूपस्य वार्तावल्याः नवाङ्कस्य प्रसारणम् अद्य प्रातः 7:30 भविष्यति। ततः एतस्यैव अङ्कस्य पुनः प्रसारणम् अद्य एव मध्याह्नात् परं 3:30 जायेत। तावत् एतेन सहैव वार्ता संस्करणमेतत् सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् समेषां मङ्गलं भूयात्। संस्कृत जो है ये हमारा संस्कृति है। संस्कृत का बहुत ज़्यादा प्रसार होना चाहिए, जिसमें वार्तावली भी उपादान है। वैश्विको गुरुरयं